मित्रमपि अष्टोकरं प्रासन्ति लोमं पादे दोमं हस्ते दोमं नेत्रे दोमं श्रोत्रेति अते प्रतिक्षणं मम सायकः किन्तु दोर्भिद्याः सदैव सर्वत्र च उपस्थितः न शक्नुवन्ति त्वं स्वकार्याय भिद्यतीयः यदा यदा ते अनुपस्थितः तदा तदा त्वं कष्टमनुभवसि स्वावलम्बनेते सर्वदा सुखमे ना कदापि कष्टमनुभवसि मित्र त्वं वचनानि श्रुत्वा मम मनसि महती प्रसन्नता जाता अहम् अधुना अहम् अपि सर्वकार्याणि स्वयमेव कर्तुम् इच्छामि अतिशोभनम् साम्प्रतं गृहं चलामि So wow.